ॐ मातृदेवो भव ॐ मातृदेवो भव ॐ पितृदेवो भव ॐ पितृदेवो भव ॐ आचार्यदेवो भव चार्य देवो भव ॐ श्रीकृष्णा ॐ श्रीकृष्ण परब्रह्मणे नमः परब्रह्मणे नमः अध अथ श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता तृतीयोऽध्यायः तृतीयोऽध्यायः कर्मयोगः कर्मयोगः अर्जुन उवाच ज्यायसी चेत् चेत, कर्मणस्ते कर्मणस्ते मता बुद्धि बुद्धि जनार्दना जनार्दना तत्म कर्मण किं नियोजयसि, घोरेजयसी केशवा, केशवा जयसि चेत नु्दिर्जनादन तत्क्षिम कर्मणि घोरे माम नियोजयसि केसवा व्यामिश्रे नेवा व्या ने वा, वाक्ये नम क्येन बुद्धिम् बुद्धिम् मोहयसी वमे मोहयसी वमे तदेकम् तदेकम् वदनिश्चित्या वदनिश्चित्या येन श्रेयोऽहम् येन श्रेयोहम् आप्नुयाम् आप्नुयाम् व्यामिश्रेणैव वाक्येन बुद्धिं मोहयसि व मे तदेकं वद निश्चित्य येन श्रेयोहमाप्नुयाम् श्रीभगवानुवाच श्रीभगवानुवाच लोकेऽस्मिन् लोकेऽस्मिन् द्विविधा द्विविधा निष्ठा पुरा प्रोक्ता पुरा प्रोक्ता मया नघ मया नघ ज्ञानयोगेन ज्ञानयोगेन साङ्ख्यानाम् साङ्ख्याना कर्मयोगेन कर्मयोगेन योगिनाम् योगिना लोकेस्मिन् द्विविधा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् न कर्मणाम् अनारम्भात् अनारम्भात्रम्भात् नैष्कर्म्यं नैष्कर्म्यं पुरुषोऽस्नुते पुरुषोऽस्नुते न च सन्यसनादेवा च सन्यसनादेवा सिद्धिं सिद्धिं समधिगच्छति अधिगच्छति न णामनारम्भात् नैष्कर्म्यं पुरुषोऽस्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति नि कश्चि नि कषि जातु तिष्ठति जातुतिषति झातिषति अकमक कर्मकत्यते कार्यते हि अवस कर्मा अवस कर्मा, सर्वाहा, प्रकृति ज गुण नशित्षण षतिकते ह्यवस कर्मा सर्व प्रकृति प्रकृतिजर्गुण कर्मेंद्रििया कर्

यास्ते मनस स्म्रिियामूात्मा मिथ्याचार सुच्य यस्व्रिया मनसा मनसा नियम्या, नियम्या आरभतेर्जुन जुन कर्मेन्द्रिय कर्मयोग असक्त असक्तः विशिष्य विशिष्य यस्ंद्रििया मनसा निम्यारभतेर्जुन कर्मेन्द्रिय कर्मयोग स विशिष्य नियतं, नियतं कुरु कर्मत्वं कर्म ज्यायो हि अकर्मणः शरीरयात्रापि च ते

लोकोय कर्म बंधन बंधन तदर्धम कर्म कौंते कौंते मुक्तसंग संग सज्ञाधत्म नोकोय कर्म बंधन तदर्थम् कर्म कौन्तेय मुक्तसङ्गः समाचर सह यज्ञाः यज्ञाः प्रजा सृष्ट्वा प्रजा प्रजापतिः प्रजापति अनेन प्रसविष्यध्वम् एषवोऽस्त्ष्ट ष्टवोऽस्विष्टा का मधुक् मधुक् सह पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एषवोऽस्त्विष्ट का मद्धुक। देवान् देवान् भावयतानेन भावयतानेन ते देवा ते देवा भावयन्तु वः भावयन्तु वः परस्परम् परस्परम् भावयन्तः भावयन्तः श्रेयः परम् ये अप्परम् अवाप्स्यथ देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परम् अवाप्स्यथा इष्टान्ष्टान् भोगान् हि वो देवाः देवाः दास्यन्ते यन्ते यज्ञभाविताः यज्ञभाविताः तैर्दत्ता तैर्दत्ता न प्रदायेभ्यः यो भुङ्क्ते यो ये ेवसः तेन एव सः इष्टान् भोगान् वो देवाः दास्यन्ते यज्ञभाविताः तैर्दत्तानप्रदायैभ्यः यो भुङ्क्तेस्तेन एव सः यज्ञशिष्टासिनः यज्ञशिष्टासिनः सन्तः सन्तः मुच्यन्ते सर्वकिल्बिषैः सर्वकिल्बिषैः भुञ्जते भुञ्जते ते त्वघं पापाः पापाः ये पचन्ति आत्मकारणात् आत्मकारणात् इष्टासिनः सन्तः मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते त्वघम् पापाः ये पचन्ति आत्मकारणात् अन्नात् अन्नात। भवन्ति भूतानि भवन्ति भूतानि पर्जन्यात् पर्जन्यात। अन्नसम्भवः <Sanam> यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म समुद्भवः अन्नाद्भवन्ति भूतानि पर्जन्यादन्नसम्भवः भवति पर्जन्यः यज्ञः कर्मसमुद्भवः समुद्भवः कर्म कर्म ब्रह्मोद्भवम् मोद्भवम् विद्धि ब्रह्माक्षराक्षर समुद्भवम् उद्भवम् तस्मात् सर्वगतम् ब्रह्मागतम् ब्रह्म नित्यम् यज्ञे नित्यम् यज्ञे कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम् तस्मात् सर्वगतम् ब्रह्म नित्यम् यज्ञे प्रतिष्ठितम् एवम् प्रवर्तितम् चक्रम् चक्रम् नानुवर्तयतीहनुवर्तयती इन्द्रियारामः इन्द्रियारामः मोघम् मोघम् पार्धार्ध पार्धा, स सजीवति सजीवति एवं प्रवर्तितं चक्रं नानुवर्तयति हयः यः अघायुरिन्द्रियारामो मोघम् पार्थस यस्त्वात्मरतिः यस्त्वात्मरतिः एव स्यात् एव स्यात् आत्मतृप्तश्च आत्मतृप्तः श्च मानवः मानवः आत्मन्येव च आत्मन्येव च सन्तुष्टः सन्तुष्टः तस्य कार्यम् तस्य कार्यम् न विद्यते ना विद्यते यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य नैव कृतेनार्धः तेनार्धः नाकृतेनेहा कश्चन कश्चन न चास्य सर्वभूतेषु सर्वभूतेषु अर्ध व्यपाश्रयः नैव तस्य कृतेनार्धो नार्धो नाकृतेनेह कश्चन न ना चास्य सर्वभूतेषु कश्चिदर्धव्यपाश्रयः तस्मात् तस्मात। असक्तः सततम् असक्त

असक्तो ह्यचरन् कर्म परमाप्नोति पूरुषः कर्म कर्म न संि संसि आस्थिता आस्था जनका जनकादय लोकसंग्रह लोकसंग्रह्यं कर्मर्हसीमर्हसी कर्म्बि संसि

यद्यदाचरति यद्यदाचरति श्रेष्ठः श्रेष्ठः तत्तदेवे तत्तदेवे इतरो जनः जनः स यत् यत् प्रमाणं कुरुते प्रमाणं कुरुते लोकः लोकः तदनुवर्तते वर्तते यद्यदाचरति श्रेष्ठः तत्तदेवेतरो जन स यत्प्रमाणम् कुरुते लोकस्तदनुवर्तते नमे, नमे। पार्धास्ति

्यहम् न वर्तेया वर्तेया जातुकर्मणि तु कर्मणि अतन्द्रितः मम वर्त्मा वर्त्मा अनुवर्तन्ते वर्तन्ते मनुष्याः मनुष्याः पार्धसर्वसाः पार्धसर्वसाः यदि न

उत्सीदेयुः सीदेयुः इमे लोकाः इमे लोकाः न कुर्याम् न कुर्याम् कर्म चेदहम् कर्म चेदहम् शङ्करस्य च करस्य च कर्ता स्याम् कर्ता स्याम् उपाहन्याम् उपाहन्याम् इमाः प्रजाः माम् प्रजाः उत्सीदेयुरिमे लोकाः गाहनकुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्याम् उपहन्यामिमाः प्रजाः सक्ता कर्म कर्मी अविद्वांसा विद्वांसा यहां विद्वान्, भारत कुद्वाद्वान् तथा चिकीर्षुः कीर्षुः लोकसङ्ग्रहम्सङ्ग्रहम् सक्ताः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्यात् विद्वान् तथा सक्तः चिकीर्षुर्लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत जनयेत् जनयेत् जोशयेत ज्ञाना कर्मसङ्गिनाम् जोषयेत् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् समा न बुद्धिभेदं जनयेतज्ञानां कर्मसङ्गिनां सर्व कर्मसङ्गिनां सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रीय गुण कर्मा कर्मसा अहंकार अहंकार विमूात्मा कर्ता कर्ता मे प्रकृते क्रीय गुण कर्मास अहंकार विमूात्मा कर्ताह मन

गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृतेः प्रकृतेः गुणसम्मूढाः गुणसम्मूढाः सज्जन्ते सज्जन्ते गुणकर्मसु गुणकर्मसु ता न कृत्स्ना कृत्स्ना विदो मन्दान् विदो मन्दान् कृत्स्न विन्ना सा विचालयेत् प्रकृतेर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दान् कृत्स्नविन्न विचालयेत् मयि सर्वाणि सर्वाणि कर्माणि कर्माणि सन्न्यस्य अध्यात्मचेतसा अध्यात्मचेतसा निराशीः निर्ममो भूत्वा ममो भूत्वा युध्यस्व युध्यस्व विगतज्वरः मयि सर्वाणि कर्माणि शन्न्यस्य ध्यात्मचेतसा निरासिर्मो युध्यस्व विगत विगतज्वर ये मे मतम ये मे मतम इदम नित्यम इदम नित्यम अनुतिष्ठन्ति अनुतिष्ठन्ति मानवाः मानवाः श्रद्धावन्तः श्रद्धावन्तः अनसूयन्तः अनसूयन्तः मुच्यन्ते मुच्यन्ते तेपि कर्मभिः तेपि कर्मभिः ये मे मतमिदं अनुतिष्ठन्ति मानवाः श्रद्धावन्तो न शूयन्तः मुच्यन्ते तेऽपि कर्मभिः येत्ेतत् एत्त्वेतत् अभ्यसूयन्तः नानुतिष्ठन्ति नानुतिष्ठन्ति मे मतम् मे मतं सर्वज्ञाना सर्वज्ञाना विमूढांस्तान् मूढांस्ताम् विद्धि नष्टान् नष्टान् अचेतसः अचेतसः एत्त्वेतदभ्यः सूयन्तः नानुतिष्ठन्ति मे मतं सर्वज्ञानविमूढांस्तान् अचेतसः सदृशम् सदृशम् चेष्टते स्वस्याः चेष्टते स्वस्याः प्रकृतेः कृतेः ज्ञानवानपि ज्ञानवानपि प्रकृतिं प्रकृतिं यान्ति भूतानि यान्ति भूतानि निग्रहः किम करिष्यति करिष्यति सदृशम चेष्टते स्वस्याह प्रकृते ज्ञानवानपि प्रकृतिम यान्ति भूतानि निग्रहः किम करिष्यति इन्द्रियस्य इन्द्रियस्य इन्द्रियस्यार्धे इन्द्रियस्यार्धे रागद्वेषौ रागद्वेषौ व्यवस्थितौ व्यवस्थितौ तयोः योः नवसं नवसम् आगच्छेत् आगच्छेत् सौह्यस्य सौह्यस्य परिपन्थिनौ परिपन्थिनौ इन्द्रियस्येन्द्रियस्यार्धे रागद्वेषौ व्यवस्थितौ तयोर्नवसमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान्, स्वधर्मो स्वधर्मो विगुण विगुण परधर्मात् परधर्मात् स्वनुष्ठितात् स्वधर्मे स्वधर्मे निधनम् श्रेयः निधनम् श्रेयः परधर्मो भयावहः श्रेयान् स्वधर्मो विगुण हा पराधरमात्सवनुष्ठितात् स्वधर्मे निधनम् श्रेयः परधर्मो भयावहः अर्जुन अर्जुनवुवाचः अधकेना अधकेना प्रयुक्तो यम् प्रयुक्तो यम् पापम् चरति पापम् चरति पुरुषः पुरुषः अनिच्छन्नपि अनिछ पि वार्ष्णेया वार्ष्णेया नियोजितः नियो अध केन प्रयुक्तोऽयम् पापं चरति पूरुषः अनिच्छन्नपि वार्ष्णेय बलादिव नियोजितः श्रीभगवानुवाच भगवानुवाच भगवानु काम एष काम एष क्रोध एषः क्रोध एषः सजोगुणो गुण समुद्भवः महाशनो महासनो महापाप्मा पाप्मा विध्येनम् विध्येनम् इह वैरिणम् इह वैरिणम् कामयेशक्रोधयेशः रजोगुणसमुद्भवः महासनो महापाप्मा विध्येनमिह वैरिणम्

ृतं धूमेनाव्रियते वह्निः यथा मलेन च यथोल्बेनावृतो गर्भः तथा तेनेदमावृतम् आवृतम् आवृतं ज्ञानमेतेन ज्ञानमेतेन ज्ञानिनो ज्ञानिनो नित्यवैरिणा नित्यवैरिणा कामरूपेण कामरूपेण कौन्तेय कौन्तेया दुष्पूरेण दुष् పోరేనా అనలేనచ అనలేనచ అవృతం జ్ఞానమేతేనా జ్ఞానినో నిత్య వైరీనా కామరూపేన కౌంతేయ దుష్పూరేనా అనలేనచ मनोबुद्धि मनोबुद्धि अठान अठान उच्य से उच्च्यमोहती मोहयती ज्ञान आवृतिया आवृतिया दिहन देहिनम, देहिनम इन्द्रियाणि मनोबुद्धिः अस्याधिष्ठानमुच्यते एतैर्विमोहयत्येषः ज्ञानमावृत्य देहिनम् तस्मायाण इंद्रियाण नियम्यायम्य भरतर्ष भरतर्ष पाप्मा प्रजहिनमजिहनम्ञा विज्ञानशनम तस्मांद्रिया ौ नियम्य भरतर्षभ पाप्मानं प्रजहिह्येनं ज्ञानविज्ञाननाशनम् इंद्रियाणि इंद्रियाणि पराण्याहुः पराण्याहुः इंद्रियेभ्यः इंद्रियेभ्यः परम मनः परम मनः मनसस्तु मनसस्तु परा बुद्धिः परा बुद्धिः यो बुद्धेः यो बुद्धेः परतस्तु सः परतस्तु सः इंद्रियानि परान्या होहुं इंद्रिये भ्यप परम मनः मनस्सतु परा बुद्धि यो बुद्धे परतस्तु सहा ये वंबुद्धे हे ये वंबुद्धे हे परंबुद्धवा परंबुद्धवा समस्त भ्यात्मा आत्मना, आत्मना जि शत्रु जहिशत्रु महाबाहो महाबाहो काम काम दुरासदुरासद बुद्धे परम बुध्वा संस्त्यात्मना जहि शत्रु महाबाहो कामरूपं दुरासदम् इति श्रीमद्भगवद्गीतासु मद्भगवद्गीतासु उपनिषत्सु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे शास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम कर्मयोगो नाम तृतीयोऽध्यायः ोऽध्यायः ॐ मातृदेवो भव ॐ मातृदेवो भव ॐ पितृदेवो भव ॐ पितृदेवो भव ॐ आचार्यदेवो भव चार्य भव ओम श्री कृष्ण ओम श्री कृष्ण परब्रह्मणे नमः परब्रह्मणे नमः जय जय श्रीमायण जय श्रीमारायण